ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 11 श्लोकं 10। ततः जलेशात् ततः जलेशात् ततो जलेशात् ततो जलेशात् सदृशं भवन्तं सदृशं भवन्तं ततो जलेशात् सदृशं भवन्तं ततो जलेशात् सदृशं भवन्तं निशम्य निशम्य बभ्राम बभ्राम निशम्य बभ्राम निशम्य बभ्राम गवेषयन् त्वां गवेषयन् त्वां गवेषयन्स्त्वां गवेषयंस्त्वां निशम्य बभ्राम गवेषयंस्त्वां निशम्य बभ्राम गवेषयंस्त्वां ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः भक्तैकदृश्यः स कृपानिधे त्वं स कृपानिधे त्वं भक्तैकदृश्यः स कृपानिधे त्वं भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् निरुन्धि रोगान् मरुदालयेश मरुदालयेश निरुन्धि रोगान् मरुदालयेश निरुन्धि रोगान् मरुदालयेश भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश